दशमस्कन्धः अथ 40 40th chapter. अक्रूर उवाच ततोऽस्म्यहं त्वाखिल हेतुहेतुम् नारायणं पूरुषमाध्यमव्ययम् यन्नाभिजातात् अरविन्दकोशात् ब्रह्माविरासीद्यत एष लोकः योस्तमग्निः पवनखमादिः महानजादिः मन इन्द्रियाणि सर्वेन्द्रियार्था विबुधाश्च सर्वे ये हेतवस्ते जगतोऽङ्गभूताः नैते स्वरूपं विदुरात्मनस्ते जादयोनात्मतया गृहीताः अजोऽनुबद्धस्य गुणैरजाया परं वेद न ते स्वरूपम् त्वां योगिनो यजन्त्यद्धा महापुरुषमीश्वरम् आध्यात्मं साधिभूतं च साधिदैवं च साधवः दया च विद्यया केचित् त्वां वै वैतानिका द्विजाः भजन्ते विततैर्यज्ञैः नानारूप अमराख्यया नाना रूप अमराख्यया
त्वाखिल कर्माणि सन्न्यस्योपशमं गताः ज्ञानिनः ज्ञानयज्ञेन यजन्ति ज्ञानविग्रहम् किल कर्माणि सन्न्यस्योपशमं गताः ज्ञानिनः ज्ञानयज्ञेन यजन्ति ज्ञानविग्रहम् अन्ये च संस्कृतात्मानः विधिना विहितेन ते यजन्ति त्वन्मया स्वां वै बहुमूर्त्येकमूर्तिकम् अन्ये च संस्कृतात्मानः विधिना विहितेन ते यजन्ति त्वन्मया स्वां वै बहुमूर्त्येकमूर्तिकम् त्वामेवान्ये शिवोक्तेन मार्गेण शिवरूपिणम् बहुवाचार्य विभेदेन भगवन् समुपासते सर्व एव यजन्ति त्वाम् सर्वदेवमहेश्वरम् येऽपि अन्यदेवता भक्ताः यद्यप्यन्यधियः प्रभो सर्व एव यजन्ति त्वाम् सर्वदेवमहेश्वरम् येऽप्यन्यदेवता भक्ताः यद्यप्यन्यधियः प्रभो यथा त्रिप्रभवानद्यः पर्जन्या पूरिता प्रभो विशन्ति सर्वतः सिन्धुम् तद्वद्वां गतयोऽन्ततः यथा त्रिप्रभवानद्यः पर्जन्या पूरिता प्रभो विशन्ति सर्वतः सिन्धुम् तद्वद्वां गतयोऽन्ततः सत्त्वं रजस्तमैति भवतः प्रकृतेर्गुणाः तेषु हि प्राकृताः प्रोक्ता मा ब्रह्मस्थावरादयः सत्त्वं रजस्तमैति भवतः प्रकृतेर्गुणाः तेषु हि प्राकृताः प्रोक्ताः ब्रह्मस्थावरादयः यं नमस्तेस्तु अविशक्तदृष्टये सर्वात्मने सर्वधियां च साक्षिणे
न प्रवाहोऽयमविद्यया कृतः प्रवाहोऽयमविद्यया कृतः पुरप्रवाहोऽयमविद्यया कृतः प्रवर्तते देवनृतिर्यगात्मसु वर्तते देवनृतिर्यगात्मसु प्रवर्तते देवनृतिर्यगात्मसु तुभ्यं नमस्तेऽस्तु अभिषक्तदृष्टये सर्वात्मने सर्वधियां च साक्षिणे पुरप्रवाहोऽयमविद्यया कृतः प्रवर्तते देवनृतिर्यगात्मसु अग्निर्मुखं ते अवनिः अङ्घ्रिवीक्षणम् अग्निर्मुखं ते अवनिः अङ्घ्रिवीक्षणम् अग्निर्मुखं ते अवनिः अङ्घ्रिवीक्षणम् सूर्यो नभो नाभिरतो दिशः श्रुतिः सूर्यो नभो नाभिरथो दिशः श्रुतिः सूर्यो नभो नाभिरथो दिशः श्रुतिः नौकं सुरेन्द्राः तव बाहवोर्नवाः योगं सुरेन्द्राः तव बाहवोर्नवाः योगं सुरेन्द्राः तव बाहवोर्नवाः क्षिर्मरुत्प्राणबलं प्रकल्पितम् क्षिर्मरुत्प्राणबलं प्रकल्पितम् क्षिर्मरुत्प्राणबलं प्रकल्पितम् अग्निर्मुखं ते अवनिः अङ्घ्रिवीक्षणम् सूर्यो नभो नाभिरथो दिशः श्रुतिः योगं सुरेन्द्राः तव बाहवोर्नवाः क्षिर्मरुत्प्राणबलं प्रकल्पितम् रोमाणि वृक्षौषधयः रोमाणि वृक्षोषधयः रोमाणि वृक्षोषधयः गोरुहा मेघा शिरोरुहा मेघा शिरोरुहा मेघा परस्य अस्ति नखानि ते द्रयः परस्य अस्ति नखानि ते त्रयः परस्य अस्ति नखानि ते त्रयः निवेशनं रात्र्यहनि प्रजापतिः निवेशनं रात्र्यहनि प्रजापतिः निवेशनं रात्र्यहनि प्रजापतिः मेढस्तु वृष्टिः तव वीर्यमिष्यते एतस्तु वृष्टिः तव वीर्यमिष्यते एतस्तु वृष्टिः तव वीर्यमिष्यते रोमाणि वृक्षोषधयः शिरोरुहा मेघाः परस्य अस्ति नखानि त्रयः निवेशनं रात्र्यहनि प्रजापतिः एतस्तु वृष्टिः तव वीर्यमिष्यते त्वयि अव्ययात्मन् पुरुषे प्रकल्पिताः अव्ययात्मन् पुरुषे प्रकल्पिताः त्वयि अव्ययात्मन् पुरुषे प्रकल्पिताः लोकाः सपाला बहुजीवसङ्कुलाः लोकाः सपाला बहुजीवसङ्कुलाः लोकाः सपाला बहुजीवसङ्कुलाः यथा जले सञ्चिहते जलौकसोऽपि यथा जले सञ्जिहते जलौकसोऽपि यथा जले सञ्जिहते जलौकसोऽपि उद्दुम्बरे वा मशका मनोमये उद्दुम्बरे वामशका मनोमये उद्दुम्बरे वामशका मनोमये त्वयि अव्ययात्मन् पुरुषे प्रकल्पिता लोकाः सपाला बहुजीवसङ्कुलाः यथा जले सञ्जिहते जलौकसोऽपि उद्दुम्बरे वामशका मनोमये श्रीहरये नमः श्रीहरये